पृष्ठं विष्णो पृष्ठं पृष्ठं विष्णोर्विष्णो पृष्ठमस्यसि पृष्ठं विष्णो पृष्ठमसि पृष्ठमस्यसि पृष्ठं पृष्ठमसि विष्णोर्विष्णोरसि पृष्ठं पृष्ठमसि विष्णोर्विष्णोरस्यसि विष्णोश्न्यत्रे श्न्यत्रे विष्णोरस्यसि विष्णोश्न्यत्रे विष्णोश्न्यत्रे श्न्यत्रे विष्णोर्विष्णोश्न्यत्रे स्थस्थश्न्यत्रे विष्णोर्विष्णोश्न्यत्रे स्थस्थश्न्यत्रे श्न्यत्रे स्थो विष्णोर्विष्णोस्थश्न्यत्रे श्न्यत्रे स्थो विष्णो श्न्यत्रे विष्णोर्विष्णोस्थस्थो विष्णो स्यो स्योर्विष्णोस्थस्थो विष्णो स्यो स्योर्विष्णोर्विष्णो स्योरस्यसि स्योर्विष्णोर्विष्णो स्योरसि स्योरस्यसि स्यो स्योरसि विष्णोर्विष्णोरसि स्यो स्योरसि विष्णो विष्णोर्विष्णोरस्यसि विष्णोर्ध्रुवं ध्रुवं विष्णोरस्यसि विष्णोर्ध्रुवं विष्णोर्ध्रुवं ध्रुवं विष्णोर्विष्णोर्ध्रुवमस्यसि ध्रुवं विष्णोर्विष्णोर्ध्रुवमसि ध्रुवमस्यसि ध्रुवं ध्रुविष्णवं वैष्णवमसि ध्रुवं ध्रुवमसि वैष्णवं वैष्णवमस्यसि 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 वैष्णवमसि वैष्णवमस्यसि वैष्णवं वैष्णवमसि विष्णवे वामं दिवे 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 वाममस्मभ्यमस्मभ्यं वामं दिवे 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 वाममस्मभ्यं दिवे दिव इति दिवे दिवे वाममस्मभ्यमस्मभ्यं वामं वाममस्मभ्यं सावीरस्मभ्यं वामं वाममस्मभ्यं अस्मभ्यगो सावीरस्मभ्यमस्मभ्यगो सावीरस्मभ्यमित्यस्माभ्यम् सावीरिति सावी वामस्य वामस्य हि क्षयस्य हि वामस्य वामस्य हि क्षयस्य क्षयस्य हि क्षयस्य देव देव क्षयस्य हि क्षयस्य देव क्षयस्य देव भूरेर्भूरेर्देव क्षयस्य देव भूरे देव भूरेर्भूरेर्देव देव भूरेरया भूरेर्देव देव भूरेरया भूरेर्भूरेरया धिया धियाया भूरेर्भूरेरया धिया धिया वामभाजो धियाया धिया वामभाजः वामभाजो धिया धिया वामभाजस्याम वामभाजो धिया धिया वामभाजस्याम वामभाजो वामभाजस्याम वामभाज इति वामभाजः यामेति स्याम नुकं विष्णोर्विष्णोर्नुकं वीर्याणि नुकं विष्णोर्विष्णोर्नुकं वीर्याणि नुकं वीर्याणि प्रप्रवीर्याणि नुकं वीर्याणि वीर्याणि प्रवोचं वोचं प्रवीर्याणि वीर्याणि प्रवोचं प्रप्रवोचं यो वोचं प्रप्रवोचं यः यो वोचं वोचं यः पार्थिवानि यो वोचं वोचं यः पार्थिवानि
यो यः पार्थिवानि विममे विममे पार्थिवानि यो यः पार्थिवानि विममे पार्थिवानि विममे विममे पार्थिवानि पार्थिवानि विममे रजागुंसि रजागुंसि विममे पार्थिवानि पार्थिवानि विममे रजागुंसि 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 विममे विममे रजागुंसि यो यो रजागुंसि विममे विममे रजागुंसि यः मम इति विममे रजागुंसि यो यो रजागुंसि रजागुंसि यो अस्कभायदस्कभायद्यो रजागुंसि रजागुंसि यो अस्कभायत् यो अस्कभायदस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थगो सधस्थमुत्तरमस्कभायदुत्तरगो सधस्थम् सधस्थगुं सधस्थमुत्तरमुत्तरगुं सधस्थं विचक्रमाणो विचक्रमाणः सधस्थमुत्तरमुत्तरगुं सधस्थं विचक्रमाणः उत्तरमित्युत्तरम् सधस्थं विचक्रमाणो